पूर्वक श्री श्री कसा देवता वसंत पूर्वक श्रीदत्तम् अहं श्री अष्टदल पूजनं तथा च नवग्रह देवता पूजनं तथा च श्री षोडश मातृका पूजनं श्रीदत्तं तथा च श्री सर्वत्र वास्तु मंडल पूजनं तथा च श्री सांब सदा रुद्र नर्मदे सांब सदा शिवाय पूजनं तथा च सुवर्ण रजत ताम्र द्रवु शीशक कामस्य लोह पाषाण आदि अष्ट शल्य मेदिनी दोष नानाविध जीव हिंसादि जन्य सकल दोष परिहार पूर्वक अस्मिन् गृहे काल निवासार्थ श्री परमेश्वर प्रीत्यर्थे सह ग्रह मखान शाला कर्म पूर्वक वास्तु शांति अहं करिष्ये। जल गए। ओम दत्तादो निवासिदादो गणपति नमः। हाथ जोड़कर प्रार्थना कीजिएगा गणेश जी का। ओम वक्रतुंड महाकाय सूर्यकोटि समप्रभा विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। नहीं हाथ नहीं आप जिस तरफ कहेंगे उस तरफ फेंकना, ठीक? इस तरह रखिए, इस पे।